श्रीमद्भागवतम् आरावद् स्कन्धं 18வது अध्यायम्। अथ अष्टादशोऽध्यायः। श्रीशुक उवाच। पृश्निस्तु पत्नी सवितुः सावित्रीं व्याहृतिं त्रयीम्, अग्निहोत्रं पशुं सोमं सातुर्मास्यं महामखान्, सिद्धिर्भगस्य भार्याङ्ग महिमानं विभुं प्रभुम्, आशिषं च वरारोहां कन्यां प्रासूत सुव्रतां, धातुगुहुस्सीनिवालिराकाचानुमतिस्तथा, सायं दर्शमथ प्रातः पूर्णमासमनुक्रमात्, अग्नेन् पुरुषाणादत्थ क्रियायां समनन्तरः, चर्षनिवर्णस्यासीद्यस्यां जातो भृगुः पुनः, वाल्मीकिश्च महायोगी वाल्मीकाधा भवत् किल, अगस्त्यश्च वसिष्ठश्च मित्रावर्णयो ऋषि, रेतशिशिक्षतु कुम्भे उर्वश्या सन्निधौ धृतम्, रेवत्यामित्रवुत्सर्गम् अरिष्टं पिप्पलं व्यधात्, पौलोम्यामेन्द्र आधत्त त्रीन् पुत्रानिति न श्रुतम्, जयन्तं वृषभं तात तृतीयं मीदुषं प्रभुः, उरुक्रमस्य देवस्य मायावामनरूपिणः, कीर्तौ पत्न्यां बृहच्छ्लोकस्तस्यासन् सौभगादयः, तत्कर्मगुणवीर्याणि काश्यपस्य महात्मनः, पश्चात् वक्ष्यां महेदित्यां यथा वावततारः, अत कस्यपदायाधान् दैतेयान् कीर्तयामि ते, यत्र भागवत श्रीमान् प्रह्लादो बलिरेव च, दिथे द्वादेव दायादौ दैत्यदानववन्दितौ, हिरण्यकशिपुर्नाम हिरण्याक्षस्य कीर्तितौ, हिरण्यकशिपुर्भार्या कयाधुर्नाम दानवी, जम्भस्य तनया दत्ता सुषुवे चतुरस्सुतान्, संह्लादं प्रगानुह्लादं ह्लादं प्राह्लादमेव च, तत्स्वसा सिंहिका नाम राहुं विप्रचितो गृहीत, शिरोहर्द्यस्य हरिचक्रेण बिबद्धोऽमृतम्, संह्लादस्य कृतिर्भार्या सूतपञ्चजनं ततः, ह्लादस्य धमनिर्भार्या सूतवाताभिमिल्वलम्, योगस्त्याय त्वदितये पेचे वातामिमिल्वलः, अनुह्लादस्य सूर्ण्यायां बाष्कलो महिषस्तथा, विरोचनस्तु प्रह्लादे देव्यास्तस्या भवद्बलिः, बाणज्येष्ठं पुत्रशतम् अशनायां ततोऽभवत्, तस्यानुभावशुश्लोक्य पश्चादेवाभिधास्यते, बाण आराध्य गिरिशं लेभे तद्घनमुख्यतां, यत्पार्श्वे भगवान् नास्ते यद्यापि पुरपालकः, मरुतस्य दिते पुत्रा चत्वारिंशन्नवाधिकाः, त आसन्न प्रजा सर्वे नीता इन्द्रेण सात्मताम्, राजोवाच। कथं त आसुरं भावम् अपोह्य उत्पत्तिकं गुरो, इन्द्रेण प्रापिता सात्म्यं किं तत्साधु कृतं हितैः, इमे श्रद्धददे ब्रह्मन् ऋषयो हि मया सह, परिज्ञानाय भगवंस्तन्नो व्याख्यातुमर्हसि, सुत उवाच। तद्विष्णुरातस्य सपादरया निर्वचो निशम्याधृतमल्पमर्थवत्, सभाजयन् संनिभृतेन चेतसा जगादसत्रायण सर्वदर्शनः, श्रीशुक उवाच।
हतपुत्रदितिशक्रपार्ष्णिग्राहेण विष्णुना मन्युना शोकदीप्तेन ज्वलन्ति पर्यचिन्तयत् कदा नु भ्रातृहन्तारम् इन्द्रियाराममुल्बणम् अक्लिन्न हृदयं पापं घातयित्वा शये सुखम् कृमिविद्भस्म संज्ञासीद् यस्येषाभिहितस्य च बुधदृक् तत्कृते स्वार्थं किं वेद निरयो यतः आशासानस्य तस्येदं ध्रुवमुन्नन्दचेतसः मदशोषक इन्द्रस्य भूयाद्येन सुतो हि मे इति भावेन स भर्दुरचचारासकृत्प्रियं शुश्रूषयानुरागेण प्रश्रयेण दमेन च भक्त्या परमया राजन् मनोज्ञैर्वल्गुभाषितैः मनोजग्राहभावन्या सुस्मितापाङ्गवीक्षणैः एवं श्रिया जडिभूतो विद्वानपि विदग्धया बाधमित्यागविवशो न तच्चित्रं हि योषिति विलोक्यैकान्तभूतानि भूतान्यादौ प्रजापतिः स्त्रियं चक्रे स्वदेहार्धं यया पुंसां मतिर्हृता एवं शुश्रूषितस्ताथ भगवान् कश्यपस्त्रिया प्रहस्य परमप्रीतो दितिमाहाभिनन्द्य च कश्यप उवाच वरं वरय वामोरु प्रीतस्तेऽहमनिन्दिते स्त्रिया भर्तरि सुप्रीते ककाम इह चागमः पतिरेव हि नारीणां दैवतं परमं स्मृतं मानस सर्वभूतानां वासुदेव श्रियःपतिः स एव देवतालिङ्गैर्नामरूपविकल्पितैः युज्यते भगवान् पुंभिः श्रीभिष्यपतिरूपधृक् तस्मात् पतिव्रता नार्य श्रेयस्कामासु मध्यमे यजन्ते अनन्यभावेन पतिमात्मानमीश्वरम् सोऽहं त्वयार्चितो भद्रे इतृग्भावेन भक्तितः तत्ते सम्पादये कामम् असतीनां सुदुर्लभम् दितिरुवाच वरदो यदि मे ब्रह्मन् पुत्रमिन्द्रहनं वृणे अमृत्युमृतपुत्राहं येन मे घातितौ सुतौ निशम्य तद्वचो विप्रो विमना पर्यतप्यतः अहो अधर्मसुमहानद्य मे समुपस्थितः अहो अद्येन्द्रिया रामो योषिन्मय्येह मायया गृहीतचेता कृपणपतिष्ये नरके ध्रुवम् कोऽतिक्रमोऽनुवर्तन्त्या स्वभावमिह योषितः दिग्मां बधाबुधं स्वार्थे यदकं त्वचिदेन्द्रियः शरद्भद्मोत्सवं वक्त्रं वचश्रवणामृतं हृदयं क्षुरादारभं स्वीनां को वेद चेष्टितम् न हि कश्चित् प्रियस्वीनाम् अन्यसाश्वासिषात्मनां पतिं पुत्रं भ्रातरं वा ज्ञान्त्यर्थे घातयन्ति च प्रतिश्रुतं ददामीति वचस्तन्न मृषा भवेत् वधं नार्हति चेन्द्रोऽपि तत्रेदम् उपकल्पते इति सञ्चिन्त्य भगवान् मारीचकुरुनन्दन उवाच किञ्चित् कुपित आत्मानं च विगर्हयन् कश्यप उवाच पुत्रस्ते भविता भद्रे इन्द्रः देवा बान्धवः संवत्सरं व्रतमिदं यद्यन्यो धारयिष्यसि दितिरुवाच धारयिष्ये व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि चेदनिषिद्धानि न व्रतं घ्नन्ति यानि तु कश्यप उवाच
न हिंस्याद्भूतजातानि न शपेन्तानृतं वदेत् न चिन्तयान्न करोमाणि न स्पृशेद्यत मङ्गलम् नाप्सुस्नायान्न कुप्येत न सम्भाषेत दुर्जनैः न वसितादौ तवासस्वजं च विधृतां क्वचित् नोच्छिष्टं चण्डिकान्नं च सामिषं वृषलाकृतं भुञ्जितोत्थक्यया दृष्टं पिबेदञ्जलिना त्वपः नोच्छिष्टा स्पृष्टसलिला सन्ध्यायां मुक्तमूर्धजा अनर्चिता संयतवाङ्ना संवीता बहिश्चरेत् नाधौतपाधा प्रयता नाद्रपाणो उदक्षिराः शयितनापराङ्नान्यैर्न नग्नान च सन्ध्ययोः दौतवासा शुचिर्नित्यं सर्वमङ्गलसंयुता पूजयेत्प्रातरशात् प्राग् गोविप्राञ्जिश्रियमच्युतम् स्त्रियो विरवतिश्चार्चेत् स्रग्गन्धबलिमण्डनैः पतिं शार्च्योपतिष्ठेत ध्यायेत् कोशगतं च तम् संवत्सरं पुंसवनं व्रतमेतदविप्लुतं धारयिष्यसि सिद्धुभ्यं शक्राः भविता सुतः वाडमित्यभिप्रेत्याथ धीतिराजन्महामणाः काश्यपं कर्बमादत्थ व्रतं चाज्ञो दधारसा मातृस्वसुराभिभ्रायमिन्द्र आज्ञायमानद शुश्रूषणेनाश्रमस्तां दितिं पर्यचरत् कविः नित्यं वनात्सु मनसः फलमूलसमित्कुशान् पत्राङ्कुरं ऋतोपश्य काले काल उपाहरत् एवं तस्या व्रतस्थाया व्रतचित्रं हरिनृप प्रेप्सु पर्यसरजिह्मो मृगहेव मृगाकृतिः नाद्यगज्जत् व्रतच्छिद्रं तत्परोऽथ महीपते चिन्तां तीव्रं गतशक्र केन मे स्यात् शिवं त्विह एकदा सा तु सन्ध्यायाम् उच्छिष्टा व्रतकर्षिता अस्पृष्टवार्यदौताङ्घ्री शुष्वापविधिमोहिता लब्ध्वा तदन्तरं शक्रो निद्रापकृतचेतसः दिते प्रविष्ट उदरं योगेशो योगमायया चकर्त शब्ददा गर्भं वज्रेण कनकप्रभं रुदन्तं शब्ददैकैकं मा रोदीरिति तान् पुनः ते तमोचु पाट्यमानाः सर्वे प्राञ्जलयो नृप नो जिघांससि किमिन्द्र भ्रातरो मरुतस्तव मा वैष्टभ्रातरो मह्यं यूयमित्याह कौशिकः अनन्यभावान् पार्षादान् आत्मनो मरुतां गणान् न मम रदितेर्गर्भ श्रीनिवासानुकम्पया बहुधा कुलिशक्षुण्णो द्रौणी अस्त्रेण यथा भवान् सकृदिष्ट्वा आदिपुरुषं पुरुषो याति साम्यतां संवत्सरं किञ्चिदूनं दित्यायद्धरि अर्चितः सजूरीन्द्रेण 50 देवास्ते मरुतो भवन् व्यपोह्य मातृदोषं ते हरिणा सोमपाकृताः दिदिरुद्धाय तदृशे कुमारान् नलप्रभान् इन्द्रेण सहितान् देवी पर्यतुष्यद निन्दिता अतेन्द्रमागताताहम् आदित्यानां भयावहम् अपत्यमिच्छन्त्यचरं व्रतमेतत् सुदुष्करम् एकसङ्कल्पितपुत्रः सप्ता भवन् कथम्
यदि ते विदितं पुत्र सत्यं कथय मां मृषा। इन्द्र उवाच अम्ब ते ह्यं व्यवसितम् उपधार्यागधोऽन्तिकम् लब्धान्तरोचितं गर्भम् अर्थबुद्धिर्न धर्मवित्। कृतो मे सप्तधा गर्भ आसन् सप्तकुमारकाः तेऽपि चैकैकशो वृक्ना सप्तधा नाभिबम्रिरे। ततस्तत्परमाश्चर्यं वीक्ष्यात् अवशितं मया महापुरुषपूजाया सिद्धिकाप्यानुषङ्गिनी। आराधनं भगवत ईहमान निराशिषः ये तु नेच्छन्त्यपि परं ते स्वार्थकुशला स्मृताः। आराध आत्मप्रतं देवं स्वात्मानं जगदीश्वरं को वृणीते गुणस्पर्शं बुधशान्नरकेऽपि यत्। तदिदं मम दौर्जन्यं बालिशस्य महीयसी क्षन्तुमर्हसि मातस्त्वं दिष्ट्या गर्भो मृतोत्थितः। श्रीशुक उवाच इन्द्रस्तयाभि अनुज्ञात शुद्धभावेन तुष्टया मरुद्भिः सह तां नत्वा जगाम त्रिदिवं प्रभुः। एवं ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि मङ्गलं मरतां जन्म किं भूय कथयामि ते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे मरुदुत्पत्तिकथनं नाम अष्टादशोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।